अष्टमः सर्गः। रामस्तु सह सौमित्रिः सुतीक्ष्णेनाभिपूजितः परिणाम्य निशां तत्र प्रभाते प्रत्यबुध्यत। उत्ताय च यथाकालं राघवसह सीतया उपस्पृश्य सुशीतेन तो येनोत्फल गन्धिना अथ तेऽग्निं सुरांश्चैव वैदेही रामलक्ष्मणो काल्यं विधिवदभ्यर्च्य तपस्विशरणे वने उदयन्तं दिनकरं दृष्ट्वा विगतकल्मषाः सुतीक्ष्णमभिगम्येदं श्लक्ष्णं वचनमब्रुवन्। सुकोषितास्म भगवन् त्वया पूज्येन पूजिताः आपृच्छामप्रयास्यामो मुनयस्त्वरयन्तिनः त्वरामहे वयं द्रष्टुं कृत्स्नमाश्रममण्डलम् ऋषीणां पुण्यशीलानां दण्डकारण्यवासिनाम् अभ्यनुज्ञातुमिच्छामः सहैभिर्मुनिपुङ्गवैः धर्मनित्यैस्तपोदान्तैर्विशेखैरिव पावकैः अवेशह्यातपोपयावत् सूर्यो नाति विराजते अमार्गेणागतां लक्ष्मीं प्राप्येवान्वयवर्जितः तावदिच्छामहे गन्तुम् इत्युक्त्वा चरणौ मुनेः ववन्दे सह सौमित्रिः सीतया सह राघवः तौ संस्पृशन्तौ चरणावृत्ताप्य मुनिपुङ्गवः गाढमाश्लिष्य सस्नेहम् इदं वचनमब्रवीत्। अरिष्टं गच्छ पन्थानं रामः सौमित्रिणा सह सीतया चानया सार्धं चाययेवानुवृत्तया पश्याश्रमपदं रम्यं दण्डकारण्यवासिनाम् येषां तपस्विनां वीरतपसा भावितात्मनां सुप्राज्यफलमूलानि पुष्पितानि वनानि च प्रशस्तमृगयूथानि शान्तपक्षिगणानि च फुल्लपङ्कजखण्डानि प्रसन्नसलिलानि च कारण्डवविकीर्णानि तटाकाणि सरांसि च द्रक्ष्यसे दृष्टिसंयाणि गिरिप्रस्रवणानि च रमणीयान्यरण्याणि मयूराभिरुतानि च गम्यतां वत्ससौमित्रे भवानपि च गच्छतु आगन्तव्यं च ते दृष्ट्वा पुनरेवाश्रमं प्रति एवमुक्तस्ततेत्युक्त्वा काकुत्स्थ सह लक्ष्मणः प्रदक्षिणं मुनिं कृत्वा प्रस्तातुमुपचक्रमे ततः शुभतरे तूणी धनुषे चायते क्षणा ददौ सीता तयोर्भ्रात्रो खड्गौ च विमलौ ततः आबध्य च शुभेतूणि चापे चादाय सस्वने निष्क्रान्तावाश्रमाद्गन्तुम् उभौ तौ रामलक्ष्मणौ शीघ्रं तौरोपसम्पन्ना वनुज्ञातो महर्षिणा प्रस्थितो धृतचापासी सीतया सह राघवौ
इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे अष्टमः सर्गः।